Good morning to everyone. Namaste. Welcome to Swami Vivekananda Yoga Channel. Yoga, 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 yoga. Aao mere dosto hum apna yoga. By chanting of Bhagavad Gita, there are so many benefits. Before sloka, deep inhale automatically. Then sloka chanting, Uddharedatma Natmanam. Means it will take some seconds. And inhalation and exhalation becomes balanced. That means from lower lobe of the lungs to upper lobe of the lung utilized here. Therefore, automatically improve the lung capacity. When you are eating any hard diet, it will not digest easily. We get some difficulties in our stomach. Then sit erect, then chant this Bhagavad Gita. After 10 to 15 minutes, your stomach will be empty. Chanting of Bhagavad Gita slokas, it's not so easy, very difficult. So you have to focus on the sloka. That means focusing is concentration. By chanting of Bhagavad Gita, improve the concentration and memory. When your mind is disturbed, turbulent, then chant the Bhagavad Gita 10 to 15 minutes. Automatically, your mind will become peace. So, today we are going to chant Raja Yoga Slokas, just 13 minutes. Please lead and follow every day. So, you will get the lot of benefits with the chanting of Bhagavad Gita. Please sit erect, close your eyes. Take a long deep breath in. यम ब्रह्मा वरुणेन्द्र रुद्र मरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः सांगपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः सुरासुरगणाः देवाय तस्मै नमः अथ श्रीमद्भगवद्गीतासु राजयोगश्लोकसङ्ग्रहः श्रीभगवानुवाच उद्धरेदात्मनात्मानम् नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवतो वर्ते
शुचौ देशे प्रतिष्ठाप्याम् स्थिरमासनमात्मनः नात्युचितं नातिनीचम् चैलाजिनकुशोत्तरम् अपाने जुह्वति प्राणम् प्राणे पानं तथा परे प्राणापानगतिरुद्वा प्राणायामपरायणाः युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समं कायशिरोग्रीवम् धारयन्नचलं स्थिरः सम्प्रेक्षनासिकाग्रं स्वम् दिशचानवलोकयन् शनैशनैरुपरमेत् बुद्ध्या द्रुतिग्रहीतयाम् आत्मसंस्तं मनः कृत्वा न किञ्चिदपि चिन्तयेत् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनःसंयम्यमच्चित्तः युक्त आसीतमत्वरः अर्जुन उवाच चञ्चलं हि मनः कृष्णा प्रमादिबलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेया वैराग्येन च गृह्यते आत्मोपम्येन सर्वत्रां समं पश्यति योऽर्जुना
सुखं वा यदि वा दुःखं सयोगी परमो मतः सुखमात्यन्तिकं यत्तात् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायम् स्थितच्छलति तत्त्वतः युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव ब्रुवोरुमध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् प्रशान्तमनसंयेनम् योगिनं सुखमुत्तमम् उपैति शान्तरजसम् ब्रह्मभूतमकल्मषम् प्रयत्नाध्यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्मसंसिद्धः रतो याति परां गतिम् योऽन्तः सुखोऽन्तरारामः ततान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजयोगश्लोकसङ्ग्रहः हरिः ॐ तत्सात् श्रीकृष्णार्पणमस्तु। उद्धरेदात्मनात्मानं बिफोर दैट यू हैव टू टेक ब्रेथ देन यू चैंट उद्धरेदात्मनात्मानं दैट मीन्स एक्सलेशन सो रिदमिक ब्रीथिंग हियर इनहलेशन एंड एक्सलेशन सो बाय चांटिंग युवर वॉइस शुड बी fluency because Sanskrit slokas are very difficult to chant so
when you chant the Bhagavad Gita slokas, you have to focus more and more on that chanting. Then automatically improve the concentration. There are a lot of benefits by chanting Bhagavad Gita. Mind becomes calm, peace.